सन्धत्तं मे लिङ्गतम् इषगुं सन्धत्तं मे लिङ्गतम् योजगुं सन्धत्तं मे लिङ्गतम् रेगुं सन्धत्तं मे लिङ्गतम् पुष्टिगुं सन्धत्तं मे लिङ्गतम् रजागुं सन्धत्तं मे लिङ्गतम् पशुं सन्धत्तं मे लिङ्गतम् सुतजनधाः देवास्वाशुक्रपाप्रणयन्तो तुरीला प्रजा प्रजनयन्तरीः शुक्रशोभिषा सुतजनधाः देवास्वामुखिताः प्रणयन्तो सुप्रजा प्रजा प्रजनयन्तरीः मन्थी मन्थिशोभिषा संजग्मानौ न पृथिव्यायुः सन्धत्तं मे लिङ्गतम् प्राणगुं सन्धत्तं मे लिङ्गतम् अपानगुं सन्धत्तं मे लिङ्गतम् ज्ञानगुं सन्धत्तं मे लिङ्गतम् चक्षुः सन्धत्तं मे लिङ्गतम् श्रोत्रगुं सन्धत्तं मे लिङ्गतम् मनः सन्धत्तं मे लिङ्गतम् वाचगुं सन्धत्तं मे लिङ्गतम् आयुर्वेदत्तम् आयुर्विज्ञाय दत्तम् आयुर्यज्ञपतये दत्तम् प्राणस्तः प्राणं मे दत्तम् प्राणैर्यज्ञाय दत्तम् प्राणैर्यज्ञपतये दत्तम् चक्षुर्मे दत्तम् चक्षुर्यज्ञाय दत्तम् चक्षुर्यज्ञपतये दत्तम् तौ देवौ शुक्लाबन्धिनौ तल्पयतं दैवीर्विजः तल्पयतं मानुषीः हितवाच्यमस्मासु धत्तं प्राणान् पशुभो प्रजामयि च यजमाने च निरस्तः षण्डः निरस्तो मर्थः अपरस्तो षण्डामर्तो सहामुना पुत्रस्य समिधुः मन्थिनः समिधुः सप्रथमः संस्कृते विश्वकर्मा सप्रथमो मित्रो वरुणो अग्निः सप्रथमो बृहस्पतिः विद्वान् नयन्त्वमानगुं सन्धत्तं मे लिङ्गतं प्राणे यज्ञाय दत्तं मानुषीरज्ञद्वे च ब्रह्मक्षत्रं परिशमोद्गमं वयं पुष्टिं सजान्तां वसन्तां सन्दत्तं स्वप्राणवपाणं ज्ञानं मनस्तत्त्वाचन्तां कृत्तिका स्वग्निमातधीता हरि ओम्।